ॐ नमो अपराजिताय ॐ अस्या वैष्णव्या पराया अपराजिता, अपराजिता महाविद्याया वामदेवो बृहस्पतिर्मार्कण्डेया ऋषयः गायतृष्णी श्रीलक्ष्मी नरसिंहो देवता ॐ क्लीं श्रीं ह्रीं बीजम् ॐ शक्तिः सकलकामनासिद्धरथम् अपराजिता विद्यामन्त्रपाठे विनियोगः ॐ नीलोत्पलदलश्यामां भुजाङ्गभरणान्वितां शुद्धस्फटसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवी वैष्णवीमपराजिताम् बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्यापभाटेनां मार्कण्डेयो महातपाः मार्कण्डेय उवाचो शृणश्वं मुनिजः सर्वे सर्वकामार्थसिद्धताम् असिद्धासाधिनीं देवीं वैष्णवीमपराजिता ॐ नमो नारायणाय ॐ नमो भगवते वासुदेवाय नमोऽस्त्वनन्दाय सहस्रशीर्षायणे शीर्ष्णोदार्णवशायने शेषभोगापर्याङ्गाय गरुडवाहनाय अमोघाय अजाय अजिताय पीतवाससे ॐ वासुदेवसङ्कर्षनप्रद्युम्नः अनिरुद्धः हयग्रीवः मत्स्यकूरुमः वराह नरसिंहः अच्युतः वामनः त्रिविक्रमः श्रीराम राम रामाय नमः वरद वरद वरदो वर्द वर्द भव नमस्तेऽस्तु नमस्तेऽस्तु स्वाहा ॐ असुरदैत्ययक्षराक्षसभूतप्रेतपिशाच कूष्माण्ड सिद्धयोगिनी डाकिनी शाकिनी स्कन्दग्रहान् उपग्रहान् नक्षत्रांश्चान्यान् हन हन पच पच मथ मथ विध्वंसय विध्वंसय विद्रावय विद्रावय चूर्णय चूर्णय शङ्खेन चक्रेण वज्रेण शूलेन गदया मुसलेन हलेन भस्मि कुरु कुरु ॐ सहस्रबाहो सहस्रप्रणायुधाय जय जय विजय विजय अजित अजित अमित अमित अपराजित अपराजित अप्रतिहत अप्रतिहत सहस्रनेत्रा ज्वलज्ज्वल ज्वल, प्रज्वल प्रज्ज्वल विश्वरूपा बहुरूपा मधुसूदना महावराहा महापुरुषा वैकुण्ठा नारायण पद्मनाभा गोविन्द दामोदरा ऋषिकेशा केशवा सर्वसुतोसादय सर्वभूतवशङ्कर सर्वदुःस्वप्नप्रभेदन सर्वयन्त्रप्रभञ्जन सर्वनागविमर्दन सर्वदेव महेश्वरा सर्वबन्धमोक्षणाय सर्वहितप्रमर्दनाय सर्वज्वरप्रणाशनाय सर्वग्रहनिवारणाय सर्वपापप्रपशनाय जनार्दनाय नमस्तेऽस्तु स्वाहा विष्णोरेयमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनि सर्वैश्च पठितां सिद्धेर्विष्णोः परमवल्लभा नाराजना सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्यां कथिता वैष्णवेशा पराजिता पठनीया प्रशस्तावात् साक्षात्सत्त्वगुणाश्रया ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अधातः स प्रवक्ष्यामि ह्यभयानपराजिता या शक्तिरमामकीवत्स रजो गुणमयी मता सर्वसत्वमयी साक्षात् सर्वमन्त्रमयी चया या स्मृता पूजिता जप्त्वा न्यस्ता कर्मान्योजिता सर्वकामदुधा वत्सशृण्वेतां प्रवति मे य इमां पराजितां परमवैष्णवीं प्रतिहतां पठन्ति सिद्धधां स्मरन्ति सिद्धां महाविद्यां जपति पठति शृणोति स्मरति धारयति कीर्तयति ना तस्यग्निर्वायो वज्रोपला शनिवर्षभयं न समुद्रभयं न ग्रहभयं न चोरभयं न शत्रुभयं न शापभयं भवा भवेत् क्वचिद्राद्धकारास्त्री राजकुलविद्वेषी विषयगरगरदवशीकरणाय विद्वेषोच्चाट्टन नवबन्धनधनभयं वा न भजेत एतमन्त्रैरृदाहृते सिद्धेरसिद्धिताः पूजतेः ॐ नमस्ते अभये अनघे अजिते अमिते अमृते अपरे अपराजिते पठते सिद्धे जयति सिद्धे स्मरती एकाकिनि निश्चेतसे समुद्रे सुगंधे एकान्नशे ध्रुवे अरुंधति गायत्री सावित्री जातवेदसे मानस्तोके सरस्वती धरणी धारिणी सौदामिनी अदिति आदिति विनिते, गौरी गान्धारी मातंगी, कृष्णे यशोदे सत्यवादिनी ब्रह्मवादिनी काली कपालिनी कलाग्रनेत्रे भद्रे निद्रे सत्योपचारकिरे स्थलगतं जलगतम् अन्तरिक्षगतम् रक्षं वा सर्वोपद्रवेभ्यः स्वाहा प्रणशते पुष्पं गर्भो वा पतते यदि ग्रियते बालको यः स्यात् काकबन्ध्याचया भवेद धारयद्यामिमं विद्याम् एते शारणोल्लप्यते गर्भिणीजीववत्सा स्यात् पुत्रसीन्याससंशयः भुर्जपत्रे त्विमा विद्याम् लिखित्वा गन्धचन्दनैः एतैर्दोषैर्लिप्यते सुभगा पुत्रिणीत्य ज भवेत् रणे राजकुले द्युते नित्यं तस्य जयो भवेत् शस्त्रं वारयते ह्येषां समरे काण्डदारुणे गल्मशूलाक्षरोणानां क्षप्रं नाशन्त्यज शिरोरोगज्वराणां च नाशिरी सर्वदेहनाम इत्येषा कथिता विद्या अवक्षा अपराजता एतस्या स्मृतिमात्रेण भयं क्वापि न जायते नोपसर्गा न रोगांश्च न नराजानो तस्कराः न राजानो न सर्पांश्च न द्वेष्टायो न यक्षराक्षसवेताला न शाकिन्यो न च अग्नेरभयं च वाताश्च न समुद्रान्येष विषाद कार्मणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणं याति वा न यत्रेषा वर्तते भया पठे वा यदि वा चित्रे पुस्तके वा मुखेऽथवा वा द्वादशे वर्तदेहभयः पुनान् हृदये विन्यस्यते देशां ध्यायन् देवी रक्त समप्रभावा रक्तमालाम्बरधरा पद्मरागासमप्रभाव आशाङ्कुशाभयरिव ललं क्रन्तव्यजग्रहान् साधकेभ्य प्रयच्छन्ति मन्त्राभरणामृतान्यपि नातं परतरं किञ्चिद्वशीकरणमुत्तमम् रक्षणं पावनं चापि नात्र कार्याविचारणा प्रातः कुमारिका पूजा खादेराभरणेरपि यदिदं वाचयन्तः स्यात् प्रीत्या प्रियत माम् हो मथातः स प्रवक्ष्यामि विद्यामयमहाबलां सर्वदुष्टप्रशमनिं सर्वशत्रूक्षयं करे दारिद्रदुःखशमणिं दौर्भाग्यं व्याधिनाशिनीम् भूतप्रेतपिशाचानां यक्ष गन्धर्वराक्षसान् दाकिने शाकिने स्कन्ध कुष्माण्डानिच नाश्चिनीं महारोद्रीं महाशक्तिं सद्यप्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः तमाहं ते प्रवक्ष्यामि सावधानामनाशृणु एकाह्निकं द्वाह्निकं च धर्मासिकं द्वेर्मासिकं त्रैमासिंक तथा चातुर्मासिकं पञ्चमासिकं षाण्मासिकं वातिकं पैतकज्वरं श्लेक्लिकं सात्रिपादिकं च तथैव सततज्वरं मुहूर्तिकं पैतिकं च शीतज्वरं विश्वमज्वरं त्राह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता ॐ भ्रूं हन हन काले गौरी धमधम विद्ये आले आले ताले ताले माले गन्धे बन्धे पचपच विद्या नाशय पापं हर हर संहारय वा दुःस्वप्नविनाशिनी कमलस्थिते विमलकामातः रजनीसन्धे दुन्धुविनादे मानसवेगे शङ्खिनी चक्रिणी गदिनी वज्रिणी शूलिनी अपमृत्युविनाशिनि विश्वेश्वरी द्रविडी द्राविडी द्राविणी द्राविणी केशवादिते पशुपासहिते दुन्धुभिदमी द्वन्द्भिरदमनमी शबरी कीर्तिगी मातङ्गी ॐ द्रं द्रं ज्रं ज्रं क्रं क्रं तुरुतुरु ॐ द्रं कुरु कुरु हेमान् द्विशन्ते प्रत्यक्षं परोक्षं पातान् सर्वान् दमदम मर्दय मर्दय तापय तापय गोपय गोपय पातय पातय शोषय शोषय उत्सादय उत्सादय वैष्णवी ब्राह्मणी माहेश्वरी कौमारी वाराही नारसिंहे ऐन्द्रे चामुण्डे महालक्ष्मी वैनायिके हवोद्रिम् आग्नेये चण्डे नैरृत्ये वायव्ये सौम्ये एषानि ऊर्ध्वमदोऽक्षरः प्रचण्डविद्ये इन्द्रोपदभागिनी ॐ नमो देवी जय विजय शांति स्वस्ति पुष्टि तुष्टे विवर्धिनि कामाङ्कुशे कामधुदे सर्वकामवरप्रदे सर्वभूतेषु मां प्रियं कुरु कुरु स्वाहा आकर्षिणि आवेशणि ज्वालमालिनि रमणि रामिणि धरणि धारिणि तपिनि तापिनि मदनि मादिनी, शोषिणि सम्मोहिनी नीलपताके महानीले महागौरे महाश्रिये महाचान्द्रे महासौरि महामयूरे आदित्यरश्मि जाह्नवे यमघण्टे किणिकिनिचिन्तामणि सुगन्धे सुरभे सुरासन्नोत्पन्ने कामदुदगये यदत्तमनिशतम् आर्यं तन्मय सिद्धतु स्वाहा ॐ स्वाहा ॐ भुः स्वाहा ॐ भुवः स्वाहा ॐ स्वस्वाहा ॐ महा स्वाहा ॐ जनहा स्वाहा ॐ तपः स्वाहा ॐ सत्यं स्वाहा ॐ भूर्भुवः स्वहा एतैवागतं पापं तत्रैवं प्रतिगच्छतु गच्छतु अमोघेश महाविद्या वैष्णवे अपराजिता स्वयं विष्णुप्रवेताञ्च सिद्धजं सिद्धं पाठतः सदा एषा महाबला नाम कथिता चे अपराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते तमोगुणमये साक्षात् रौद्री शक्तिरियंवता कृतान्तेऽपि यतोऽभीत पादमूले व्यवस्थितः मूलाधारे निषेद्येतां रात्रावीनं च संस्मरेत नीलजीमुतसङ्काशां तडिकपिलकेशिकाम् उद्धतादित्यसङ्काशां नेत्रत्रजविराजितां शक्तित्रिशूलं शङ्खञ्च पानपात्रं च बिभ्रतिं व्याघ्रचर्मपरिधानां किङ्कनेजालमण्डितां धावन्ती पादुकाहितपादकां दंष्ट्राकरालावदनां व्यालकुण्डलभूषितां व्याप्तवक्त्रां जललिब्धां भ्रुकटिकुटिलानृकां स्वभक्ताद्वेषदां रक्तुं पिबन्ति पानपात्रतः सप्तधातुं शोषयन्ति क्रूडदृष्टाविलोकनात् त्रिशूलेन च जिह्वायां कीलयन्ती मुहुर्मुहुः पाशेन बद्धतां साधान् मावन्तीं तददन्तिके ऊर्ध्वराद्रस्य समये देवीं ध्याये महाबलां यस्य यस्य वदेन्नाम जपे मन्त्रं निशान्तके तस्य तस्य तथा वस्यां कुरुते सापि योगिनी ॐ बले महाबले असिद्धे साधिनि स्वाहेति अमोघां पठति सिद्धां श्रीवैष्णवीं ध्यायताम् श्री, श्री अपराजिता विद्यां ध्यायेत दुःस्वप्ने दुरारिष्टे च दुरनिमित्ते तथैव च व्यवहारे भवे सिद्धि पठेद्विघ्नोपशान्तये यदत्र पाठे जगदम्बगे मया विसर्गबिन्दुक्षरहाणि मिलितिं तदस्तु सम्पूर्णतं प्रजान्तु मे सङ्कल्पसिद्धिरस्तु सदैव ज्ञायता तव तत्त्वं न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेवी तादृशाय नमो नमः तादृशाय नमो नम ॐ नम इति श्री त्रैलोक्यविजया अपराजितस्तोत्रम् सम्पूर्णम् ॐ तत्सदजगदम्बर्पणमस्तु